धातु रूपाणि भू धातु भव होना लट् लकारः वर्तमान काल एकवचनं द्विवचनं बहुवचनं प्रथमः पुरुषः भवति भवतः भवन्ति मध्यमः पुरुषः भवसि भवथः भवथ उत्तमः पुरुषः भवामि भवावः भवामः लिट् लकारः भविष्यत्काल प्रथमः पुरुषः भविष्यति भविष्यतः भविष्यन्ति मध्यमः पुरुषः भविष्यसि भविष्यथः भविष्यथ उत्तमः पुरुषः भविष्यामि भविष्यावः भविष्यामः लङ् लकारः भूतकाल प्रथमः पुरुषः अभवत् अभवताम् अभवन् मध्यमः पुरुषः अभवः अभवतम् अभवत उत्तमः पुरुषः अभवम् अभवाव अभवाम लोट् लकारः आज्ञावाचक भवतु भवताम् भवन्तु भव भवतम् भवत भवानि भवाव भवाम विधिलिङ्ग् लकारः चाहिए के अर्थ में भवेत् भवेताम् भवेयुः भवेः भवेतम् भवेत भवेयम् भवेव भवेम नम धातु नमस्कार करना लट् लकारः वर्तमान काल नमति नमतः नमन्ति नमसि नमथः नमथ नमामि नमावः नमामः लिट् लकारः भविष्यत् काल नंस्यति नंस्यतः नंस्यन्ति नंस्यसि नंस्यथः नंस्यथ नंस्यामि नंस्यावः नंस्यामः लङ् लकारः भूतकाल अनमत् अनमताम् अनमन् अनमः अनमतम् अनमत अनमम् अनमाव अनमाम लोट् लकारः आज्ञावाचक नमतु नमताम् नमन्तु नम नमतम् नमत नमानि नमाव नमाम विधिलिङ्ग् लकारः चाहिए के अर्थ में नमेत नमेताम् नमेयुः नमेः नमेतम् नमेत नमेयम् नमेव नमेम क्री धातु करना लट् लकारः वर्तमान काल करोति कुरुतः कुर्वन्ति करोषि कुरुथः कुरुथ करोमि कुर्वः कुर्मः लिट् लकारः भविष्यत् काल करिष्यति करिष्यतः करिष्यन्ति करिष्यसि करिष्यथः करिष्यथ करिष्यामि करिष्यावः करिष्यामः लङ् लकारः भूतकाल अकरोत् अकुरुताम् अकुर्वन् अकरोः अकुरुतम् अकुरुत अकर्वम् अकुर्व अकुर्म लोट् लकारः आज्ञावाचक करोतु कुरुताम् कुर्वन्तु कुरु कुरुतम् कुरुत करवाणि करवाव करवाम विधिलिङ्ग् लकारः चाहिए के अर्थ में कुर्यात् कुर्याताम् कुर्युः कुर्याः कुर्यातम् कुर्यात् कुर्याम् कुर्याव कुर्याम पा पिब धातु पीना लट् लकारः वर्तमान काल पिबति पिबतः पिबन्ति पिबसि पिबथः पिबथ पिबामि पिबावः पिबामः लिट् लकारः भविष्यत् काल पास्यति पास्यतः पास्यन्ति पास्यसि पास्यथः पास्यथ पास्यामि पास्यावः पास्यामः लङ् लकारः भूतकाल अपिबत् अपिबताम् अपिबन् अपिबः अपिबतम् अपिबत अपिबम् अपिबाव अपिबाम लोट् लकारः आज्ञावाचक पिबतु पिबताम् पिबन्तु पिब पिबतम् पिबत पिबानि पिबावः पिबाम विधिलिङ्ग् लकारः चाहिए के अर्थ में पिबेत पिबेताम् पिबेयुः पिबेः पिबेतम् पिबेत पिबेयम् पिबेव पिबेम रुद् धातु रोना लट् लकारः वर्तमान काल रोदिति रुदितः रुदन्ति रोदिषि रुदिथः रुदिथ रोदिमि रुदिवः रुदिमः लिट् लकारः भविष्यत् काल रोदिष्यति
रोदिष्यतः रोदिष्यन्ति, रोदिष्यसि रोदिष्यथः रोदिष्यथ, रोदिष्यामि रोदिष्यावः रोदिष्यामः। लङ् लकारः भूतकाल। अरोदत् अरुदिताम् अरुदन्, अरोदः अथवा अरोदीः, अरुदितम् अरुदित, अरोदम् अरुदिव अरुदिम। लोट् लकारः आज्ञावाचक। रुदितु रुदितं रुदन्तु, रुदिः रुदितं रुदित, रोदानि रोदाव रोदाम। विधिलिंग लकारः चाहिए के अर्थ में। रुद्यात् रुद्याताम् रुद्युः, रुद्याः रुद्याताम् रुद्यात्, रुद्याम् रुद्याव रुद्याम्। अस् धातु होना। लट् लकारः वर्तमान काल। अस्ति स्तः सन्ति, असि स्थः स्थ, अस्मि स्वः स्मः। लिट् लकारः भविष्यत् काल। भविष्यति भविष्यतः भविष्यन्ति, भविष्यसि भविष्यथः भविष्यथ, भविष्यामि भविष्यावः भविष्यामः। लङ् लकारः भूतकाल। आसीत् आस्ताम् आसन्, आसीः आस्तम् आस्त, आसम् आस्व आस्म। लोट् लकारः आज्ञावाचक। अस्तु स्ताम् सन्तु, एधि स्तम् स्त, असानि असाव असाम। विधिलिंग लकारः चाहिए के अर्थ में। स्यात् स्याताम् स्युः, स्याः स्यातम् स्यात, स्याम् स्याव स्याम। गम गच्छ धातु जाना। लट् लकारः वर्तमान काल। गच्छति गच्छतः गच्छन्ति, गच्छसि गच्छथः गच्छथ, गच्छामि गच्छावः गच्छामः। लिट् लकारः भविष्यत् काल। गमिष्यति गमिष्यतः गमिष्यन्ति, गमिष्यसि गमिष्यथः गमिष्यथ, गमिष्यामि गमिष्यावः गमिष्यामः। लङ् लकारः भूतकाल। अगच्छत् अगच्छताम् अगच्छन्, अगच्छः अगच्छतम् अगच्छत, अगच्छम् अगच्छाव अगच्छाम। लोट् लकारः आज्ञावाचक। गच्छतु गच्छताम् गच्छन्तु, गच्छ गच्छतम् गच्छत, गच्छानि गच्छाव गच्छाम। विधिलिंग लकारः चाहिए के अर्थ में। गच्छेत् गच्छेताम् गच्छेयुः, गच्छे गच्छेतम् गच्छेत, गच्छेयम् गच्छेव गच्छेम। या धातु जाना। लट् लकारः वर्तमान काल। याति यातः यान्ति, यासि याथः याथ, यामि यावः यामः। लिट् लकारः भविष्यत् काल। यास्यति यास्यतः यास्यन्ति, यास्यसि यास्यथः यास्यथ, यास्यामि यास्यावः यास्यामः। लङ् लकारः भूतकाल। अयात् अयाताम् अयुः, अयाः अयातम् अयात, अयाम् अयाव अयाम। लोट् लकारः आज्ञावाचक। यातु याताम् यान्तु, याहि यातम् यात, यानि याव याम। विधिलिंग लकारः चाहिए के अर्थ में। यायात् यायाताम् यायुः, यायाः यायातम् यायात, यायाम् यायाव यायाम। पठ धातु पढ़ना। लट् लकारः वर्तमान काल। पठति पठतः पठन्ति, पठसि पठथः पठथ, पठामि पठावः पठामः। लिट् लकारः भविष्यत् काल। पठिष्यति पठिष्यतः पठिष्यन्ति, पठिष्यसि पठिष्यथः पठिष्यथ, पठिष्यामि पठिष्यावः पठिष्यामः। लङ् लकारः भूतकाल। अपठत् अपठताम् अपठन्, अपठः अपठतम् अपठत, अपठम् अपठाव अपठाम। लोट् लकारः आज्ञावाचक। पठतु पठताम् पठन्तु, पठ पठतम् पठत, पठानि पठाव पठाम। विधिलिंग लकारः चाहिए के अर्थ में। पठेत् पठेताम् पठेयुः, पठेः पठेतम् पठेत, पठेयम् पठेव पठेम।
लिख धातु लिखना। लट् लकारः वर्तमान काल। लिखति लिखतः लिखन्ति। लिखसि लिखथः लिखथ। लिखामि लिखावः लिखामः। लिट् लकारः भविष्यत्काल। लिखिष्यति लिखिष्यतः लिखिष्यन्ति। लिखिष्यसि लिखिष्यथः लिखिष्यथ। लिखिष्यामि लिखिष्यावः लिखिष्यामः। लङ् लकारः भूतकाल। अलिखत् अलिखताम् अलिखन्। अलिखः अलिखतम् अलिखत। अलिखम् अलिखाव अलिखाम। लोट् लकारः आज्ञावाचक। लिखतु लिखताम् लिखन्तु। लिख लिखतम् लिखत। लिखानि लिखाव लिखाम। विधिलिङ्ग् लकारः चाहिए के अर्थ में। लिखेत लिखेताम् लिखेयुः। लिखेः लिखेतम् लिखेत। लिखेयम् लिखेव लिखेम।